अद्य वयं विजयपुरतः मन्त्रालयमार्गे स्मः। इदानीं वयम् इन्धनतैलस्थानके स्मः। यानस्य कृते इन्धनतैलपूरणम् अनिलपूरणं च कुर्वन्तः सन्ति। विजयपुरतः अस्माकं प्रयाणं प्रातःकाले 6 आरब्धम् अभवत्। प्रातराशार्थम् अहं पृथुकं दधिं च आनीतवती अस्मि। अधुना समयः 10:30। प्रातराशं तु अभवत्। इदानीं पुनः प्रयाणम् आरब्धम्। इदानीम् 11:00। रायचूरुनगरे वयं स्मः। इदानीं 12:00। वयम् इदानीं मन्त्रालये स्मः। श्रीराघवेन्द्रस्वामिमठस्य विजयीन्द्रवसतिगृहे अस्माकं कृते प्रकोष्ठः लब्धः। 12:30 वयं मन्त्रालयमठं गतवन्तः। मठस्य पार्श्वे मञ्चालम्मदेव्याः मन्दिरमस्ति। मञ्चालम्मदेव्याः दर्शनं स्वीकृत्य नमनं कृत्वा तदनन्तरं राघवेन्द्रस्वामिनः मठं गतवन्तः।